नमस्ते प्रिय प्रेक्षकाः। अत्र वयं ज्योतिषशास्त्रे वराहमिहिरहोरायाः दिग्ग्रहयोगमिति 14 अध्याये योगफलानि चर्चां कुर्मः। आदौ दिग्ग्रहयोगफलानि एव वयं पठामः। अत्र आदौ सूर्यचन्द्रयोः योगः एव वयं चर्चां कुर्मः। तिग्मांशुर्जनयत्युषेशसहितो यन्द्राश्मकारं नरं। श्लोकस्य प्रथमभागः एषः एव। तिग्मांशुः जनयति उषेशसहितः। उषेशसहितः चन्द्रेण सहितः अथवा चन्द्रेण सागम अथवा समं तिग्मांशुः सूर्यः यन्द्र अश्मकारं नरं जनयति। सः यन्द्र अश्मकारनरः भवति। अत्र जलग्रहस्य चन्द्रस्य तीक्ष्णग्रहस्य उग्रग्रहस्य घोरग्रहस्य सूर्यस्य च दिग्ग्रहयोगे संयोगे चन्द्रस्य जलत्वं विनष्टं भवति। अत्र सूर्यचन्द्रयोः दिग्ग्रहयोगे चन्द्रः बलहीनः भवति। यतः अमावास्याम् अथवा अमावास्यसमये एव 14 तिथ्याम् अथवा प्रतिपदतिथ्यामेव सूर्यचन्द्रमसोः योगः जायते। अतः चन्द्रस्य जलत्वं विनष्टं करोति। अत्र यान्त्रिक अश्मकारविषये सः निपुणः भवति इति श्लोकस्य आशयः। अत्र सूर्यस्य प्राधान्यमेव अस्मिन् दिग्ग्रहयोगे वर्धयति। अतः अत्र श्लोकस्य अस्य आशयः यदि चन्द्रेण सह रविः वर्तते तर्हि यन्द्राश्मकारं नरं जनयति। अत्र यान्त्रिकविषये वस्तिनेत्रादीन् वैद्योपकरणान् छायां मापयन्तः होरायन्त्रान् जलोद्धारणयन्त्रान् बुद्धिवैभवयन्त्रान् च जनयति इति सूक्ष्मरूपेण अर्थमवगन्तुं शक्यते। अश्मविषये सः कृष्णशिलादिकर्मणि सः समर्थश्च भवति। पुरातनकाले देवालयसमुच्चये कृष्णशिलाशिल्पानि बृहत्तमरूपेण द्रष्टुं शक्यन्ते। अतः तादृश अश्मविषये एव ईदृश दिग्ग्रह संयोगजातः कुशलः भवति इति अस्य श्लोकस्य सारांशः। धन्यवादः।